मासं यावत् सर्वे मम वचनं श्रुतवन्तः। अतः अद्य विशेषतः मया वक्तव्यं नास्ति, तथापि वक्तुम् अवसरः दत्तः इत्यतः मम अनुभवः। देवी मया संस्कृतभारत्यां महाविद्यालये एवं बहुषु प्रशिक्षणवर्गेषु एवं बहुत्र अध्यापनं कृतं। सर्वत्रापि क्रमः कश्चन भिन्नः अभवत्। अत्र विशिष्य व्योम पाठशालायां यः पाठः मया कृतः, वस्तुतः पूर्वम् एवमासीत्, सङ्गणकज्ञाः संस्कृतं न जानन्ति, संस्कृतज्ञाः सङ्गणकं न जानन्ति इति। किन्तु प्रायः इदानीं वर्षत्रये कोरोना लाक्डौन् इत्यादिषु उभयमपि जानीतः इति एवं सामान्यतः व्यवस्था आगता। अतः वयमपि किञ्चित् कदाचित् मध्ये मम टेक्निकल प्रॉब्लम जातं स्यात्। अतः अहम् आदवेव वसुधा अत्र वेङ्कटसुब्रह्मण्य महोदयः, सौम्या भगिनी, विशेष्य श्वेता, वसुधा, महेश्वरी, एतान् सर्वान् अपि अहम् अभिनन्दामि। बहु बहु धन्यवादं वदामि, यतः प्रतिदिनं लिंक प्रेष्यमाणम् आसीत्, अत्र ओपन न भवति स्म। किन्तु अनन्तरं तु कक्षा प्रावर्तत, प्राचलत्। छात्राणाम् अनुभवः मया अद्य श्रोतव्यः, किन्तु मम अत्र काचित् तृप्तिः अस्ति यत् अनेन माध्यमेन व्योमा पाठशालायाम् इदं प्रथमवारम् अहं पाठनं कृतवती। मम इष्टम् आसीत्, यद्यपि मया साहित्यशास्त्रम् अधीतं, किन्तु अत्र सुभाषितानि स्युः अथवा पुराणानि किमपि स्यात् नाम, यथा एकमेव अहमपि वक्तुम् इच्छामि। आनन्दमहोदयेन यदुक्तं, चतस्रः परीक्षाः भवन्ति, अत्रापि इदानीं सामान्यतः संस्कृतभारत्याम् अत्रैव बहवः छात्राः कोविड समाप्त कोविदाः सन्ति, अग्रे न गच्छति, विच्छित्तिः भवति इति सत्यं। तदर्थं सर्वैः अपि अग्रे गन्तव्यं, तेन सम्यक् मार्गः दर्शितः छात्राणाम् उपयोगाय भवतु इति एकं। तेन यथा उक्तं शास्त्ररचना इति, बहुनां कष्टं स्यात्, किन्तु असाध्यं किमपि नास्ति इति यद्वयं वदामः। अतः यदि प्रयत्ने क्रियेत तर्हि कृते सति किं न सिद्ध्यति। अतः अस्माकम् अपि अत्र संस्कृतभारत्यां सम्भाषणतः शास्त्रपर्यन्तम् इति लक्ष्यमस्ति। अत्रापि व्योम मध्ये संस्कृतं, संस्कृतिः, संस्कारः इति एवम् एतेषां लक्ष्यम् अस्ति। एतत् बहु सम्यक् अस्ति। वस्तुतः मम अत्र आश्चर्यम् अभवत्, 50 सहस्राधिक छात्राः अत्र रिजिस्टर् कृता, नाम अस्यां कक्षायाम् इति न आहत्य, तन्नाम देशे विश्वे जनाः संस्कृतम् इच्छन्ति, पठितुम् इच्छन्ति, तत्र यत् ज्ञानमस्ति ज्ञातुम् इच्छन्ति, परन्तु ततोपि अग्रे गन्तव्यमिति सर्वेषामपि आशा अपेक्षा वर्तते। इदानीं यानि सुभाषितानि मया अत्र अस्यां कक्षायां पाठितानि अत्यन्तं सुन्दराणि मया एव चितानि आसन्। अतः वयं यत् पठामः अथवा यत् किमपि ज्ञानं प्राप्नुमः, तत् केवलं पुस्तकस्थं न स्यात्, तस्य प्रयोजनम् अस्माकं जीवने स्यात् अग्रे इत्येव। कश्चन विनोदाय वदति स्म, इदानीं किमस्ति, या विद्या सा विमुक्तये इति वयं शृणुमः, किन्तु या विद्या सा नियुक्तये इति तन्मात्रं न भवेत्। नियुक्ते इत्युक्ते अपॉइंटमेंट, वयं डिग्री प्राप्नुमः, पठामः, कुत्रापि जॉब प्राप्नुमः, सो तत्र नियुक्तिः भवति। अतः नियुक्तिः अपि अपेक्षिता, जीवनं तु करणीयम् अस्माभिः, लौकिकं जीवनम्। अतः या विद्या सा विमुक्तये इति तदपि चिन्तयन्तः तज्ज्ञानम् आत्मनि वयं साक्षात्कारं कुर्वन्तः अग्रे गच्छेम इति। तत्र अद्य अवसरः प्राप्तः, एतद् अन्तिमदिनम् इत्यतः अहं वदामि, श्रीनिवास महोदयः वा कः इति अहं न स्मरामि, नमः इति पदं मया तत्र पाठनसमये अव्ययम् इति मात्रं लिखितम् आसीत्,
किन्तु तद् उभयमपि अस्ति इति अद्य अहं उक्त्वा समापयितुम् इच्छामि। नमः नमसि नमांसि इति नपुंसकलिङ्गेपि अस्ति, किन्तु अव्ययमपि अस्ति, उभयता अपि अस्ति तत्र कोशे। यथा भूयांसि नमांसि इति एवं प्रयोगः अस्ति, अव्ययमपि वर्तते। तद् ह्यः अहं तावद् वक्तुं न शक्तवती, प्रायः अन्तिम कक्षायाः अन्तिमभागे, अतः तद् अद्य आहत्य अहम् अत्र सन्तोषम् अनुभूतवती अस्यां कक्षायाम् अध्यापनं कृत्वा। छात्राणाम् अनुभवाः श्रोतव्याः। आहत्य व्योमा टीम्, व्योमा गणः अस्ति, सर्वेभ्यः धन्यवादं वक्तुम् इच्छामि अवसरं दत्तवन्तः। विशिष्य वेङ्कटसुब्रह्मण्यं महोदयः अद्य अत्र प्रायः नास्ति, सः तस्मै अपि मम कृतज्ञताः समाप्य विस्तरेण विरमामि।